श्री शनि कवचम्। अस्य श्री शनैश्चर कवच स्तोत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं वां शक्तिः यं कीलकं मम शनैश्चर कृत पीडा परिहारार्थे जपे विनियोगः। करन्यासः शां अंगुष्ठाभ्यां नमः, शीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शैं अनामिकाभ्यां नमः, शौं कनिष्ठिकाभ्यां नमः, शः करतलकर पृष्ठाभ्यां नमः। अंगन्यासः शां हृदयाय नमः, शीं शिरसे स्वाहा, शूं शिखायै वषट्, शैं कवचाय हुं, शौं नेत्रत्रयाय वौषट्, शः अस्त्राय फट्। ध्यानं चतुर्भुजं शनिं देवं चापतूणी कृपाणकं वरदं भीमदंष्टं च नीलांगं वरभूषणं नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतं ज्वालोर्ध्वमकुटाभासं नीलघृद्ररथावहं मेरुं प्रदक्षिणं कृत्वा सर्वलोकाभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम्। अथ कवचं शनैश्चरः शिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरु मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः। य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् अवाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति। इति श्रीपद्मपुराणे श्रीशनिकवचं सम्पूर्णम्।